वृणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवीः स्वस्तिरस्तु नः स्वस्तिर्मांसेभ्यः ऊर्ध्वं जगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ओम शांति शांति शांतिः। ओम हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीरूपं तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मैर्मे नश्यत त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानुतपसानुदन्तमायान्तरायाश्च बाह्या अलक्ष्मैः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददात मे क्षुप्तिभासामलां ज्येष्ठामलक्ष्मैर्नाशयाम्यहम् अभूतिमसमृद्धिश्च सर्वार्णर्निधमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां त्वामिपोहह्वये श्रियं श्रीर्मे भजतो अलक्ष्मैर्मे नश्यतो मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य स्त्रीयजतां यशः कर्धमेन प्रजा भूता महि सम्भव कर्धमा श्रियं वा श्रियमे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतवसमे गृहे निजदेवीं मातरं श्रियं वा श्रियमे कुले आर्द्रां यक्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदममावह तामावाह जातवेदो लक्ष्मीः मनपगामिनीं यस्यां हिरण्यं विन्देहं प्रभूतं गावोदास्योऽश्वान् विन्देहं पुरुषानहं यशुचिप्रयतो भूत्वा जुहूयाद्याजमन्वहं श्रियः पञ्चदश पञ्च श्रीकामः सततं जपेत् आनन्दकर्धमश्चैव चिक्लेद इति विश्रुतः ऋषयस्ते त्रया पुत्रा स्वयं श्रीदेवी देवता पद्मासने ऊरुपद्माक्षी पद्मसम्भवे त्वं वामजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोधायी धनधायी महाधने धनं मे शतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्तश्वाजविगोरसं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीर्मुपास्महे धनमग्नि धनं वायु धनं सूर्यो धनं विसुः धनमिन्द्रोर्बृहस्पतिर्वर्णं धनमश्नुते वैनतेय सोमं बिभतु वृत्रः सोममह्यं ददातु सोमिनि न क्रोधो न समाश्चर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां श्रीसूक्तं जपेत् सदा वर्षन्तु तेव भावरिदिवो रोहन्तु सर्वबीजा न्यवब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षि विश्वप्रिये विष्णुमनोनुकूलं तत्पादपद्मं मयि सन्निधत्स्व या सा सनस्ता विपुलकटितटी पद्मपत्राय दाक्षि गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितस्नाभिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवमणितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मी च प्रसन्न मम सर्वदा
परां कुशोपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बकी देवी नारायणी नमोऽस्तुते। ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ महादेव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात्। ॐ महादेव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात्। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यधिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वत्शेषानः यदन्नेनातिरोहति एतागावस्य महिमान् अधोऽध्यायागुंस्य पुरुषः पादस्य विश्वाभूतानि त्रिपादस्यामृतं दिविः त्रिपादोर्ध्वमुदयत्पुरुषः पादोऽस्येहापवात्मनः ततो विश्वं जक्रामत शासनानशने अभिः तस्माद् जायत विराजोऽधिपुरुषः स जातोऽत्यरिष्यत पश्चाद्भूमिमधोपुरः यत्पुरुषेण विशा देवा यज्ञमदन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैद्भशरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमितकृताः देवा यज्ञं धनुवानाः अबध्नन् पुरुषं वशं त्वं यज्ञं बर्हि प्रोक्षन् पुरुषं जातमग्रत येन देवा यजन्त साध्या ऋचयश्वे तस्मात् यज्ञाः सर्वहृतः ऋचः सामानि जज्ञरे छन्दागुंसि जज्ञरे तस्मात् यजुस्तस्मात् जायत तस्मादश्वा जायन्त एके चोभयादतः गावोह जज्ञरे तस्मात् जाता जामयः यत्पुरुषं व्यदतो कथिताभ्यमकल्पयन् मुखिं किमुस्सक्षं शीर्ष्णोज्जोऽसमुवर्ततात् पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम्मकल्पयन् वेदाः वेदं पुरुषं महन्तम् आदित्यवर्णं नमदस्तो भारे सर्वाणि रूपाणि चित्रधीरः नामानि कृत्वा भीतज्ञथास्ते दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रहितश्चदस्रः त्वामेवं विद्वान् अमृतेऽहमभवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाहं न हीमानस्वयन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूतपृथिव्यर्षाश्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदिधद्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रेः वेदाः वेदं पुरुषं महन्तम् आदित्यवर्णं नमदस्तो भारे सर्वाणि रूपाणि चित्रधीरः नामानि कृत्वा भेदज्ञतास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रहितश्चदस्रः त्वामेवं विद्वान् अमृतेऽहमभवति नान्यपन्था विद्यते यनाय प्रजापतिश्च दिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य दीनां परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आदपतिः यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋचां ब्राह्म्यं जनयन्तः देवा अग्ने तदध्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा शन्वसे प्रीष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वेन् नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनीषाण अमं मनीषाण सर्वं मनीषाण तच्छन्योरावृणीमहे गातुं यज्ञपदे दैवीः स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं श्रीमाता जय माता जय जय माता ओम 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 श्री अम्बे जय जगदम्बे ओम श्री अम्बे जय जगदम्बे ओम
ఓం శ్రీమాతా జయ మాతా జయ జయ మాతా ఓం శ్రీ మాతా జయ మాతా జయ జయ మాతా ఓం శ్రీ దుర్గా జయ దుర్గా జయ జయ దుర్గా ఓం శ్రీ దుర్గా జయ దుర్గా జయ జయ దుర్గా ఓం శ్రీ అంబే జయ జగదంబే ఓం శ్రీ అంబే జయ జగదంబే ఓం శ్రీ కాళీ జయ జగ కాళీ ఓం శ్రీ కాళీ జయ జయ కాళీ ఓం శ్రీ కాళీ జయ కాళీ ఓం శ్రీ మాతా జయ జయ మాతా ఓం శ్రీ మాతా జయ జయ మాతా ఓం శ్రీ కాళీ జయ జయ కాళీ ఓం శ్రీ కాళీ జయ జయ కాళీ ఓం శ్రీ అంబే జయ జగదంబే ఓం శ్రీ అంబే జయ జగదాంబే ఓం శ్రీ మాతా జయ జయ మాతా ఓం శ్రీ మాతా జయ జయ మాతా ఓం శ్రీ దుర్గా జయ జగ దుర్గా ఓం శ్రీ దుర్గా జయ దుర్గా ఓం శ్రీ లక్ష్మీ జయ జయ లక్ష్మీ ఓం శ్రీ లక్ష్మీ జయ జయ లక్ష్మీ ఓం శ్రీ లక్ష్మీ జయ జయ లక్ష్మీ ఓం శ్రీ లక్ష్మీ జయ లక్ష్మీ ఓం శ్రీ మాతా జయ జయ మాతా ఓం శ్రీ మాతా జయ జయ మాతా ఓం శ్రీ కాళీ జయ జయ కాళీ ఓం శ్రీ కాళీ జయ జయ కాళీ ఓం శ్రీ దుర్గా జయ జయ దుర్గా ఓం శ్రీ దుర్గా జయ దుర్గా ఓం శ్రీ దుర్గా జయ జయ దుర్గా ఓం శ్రీ దుర్గా జయ జయ దుర్గా ఓం శ్రీ మాతా జయ జయ మాతా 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 ఓం శ్రీ అంబే జయ జగదంబే ఓం శ్రీ అంబే జయ జగదాంబే జై మాతా జై జై మాతా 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 జై కాళీ జై జై కాళీ జై కాళీ జై జయ కాళీ జై కాళీ జై జయ కాళీ జై లక్ష్మీ జై జయ లక్ష్మీ జై లక్ష్మీ జై జయ లక్ష్మీ జై